ॐ गङ्गणपते नमः। पीतवर्णाय नमः। ॐ श्रीं हरिद्रावर्णाय वक्रतुण्डाय धीमहि गौरीसुताय देवाय गणनाथाय ते नमः। हरिद्राभं सुवर्णाभं पीताम्बरधरं प्रभुं मोदकप्रियहस्तं तं वन्दे विघ्नविनाशकम्। सिन्दूरारुणगात्रं त्वां पीतचन्दनचर्चितं भक्तानुग्रहकर्तारं वन्दे सिद्धिविनायकम्। लम्बोदरं महाकायं चन्द्रकोटिसमप्रभं ज्ञानभक्तिप्रदातारं वन्दे त्वां गणनायकम्। पीतपुष्पप्रियं देवं पीतगन्धानुलेपनं हरिद्रामोदसंयुक्तं भजे विघ्नविनाशनं। यत्र त्वन्नाम कीर्तेत भक्तिभावसमन्वितं तत्र लक्ष्मी स्थिरा नित्यं सुखशान्तिर्विराजते। दुःखदारिद्र्यनाशाय रोगशोकविनाशिने सर्वकार्यप्रसिद्ध्यर्थं नमस्ते हरिद्रगणपते। विद्यां बुद्धिं बलं कीर्तिं सौभाग्यं च प्रयच्छ मे। सङ्कटेषु सदा पाहि त्वमेव शरणं मम। पीतवर्ण प्रभो देव करुणासागर प्रभो भक्तवत्सल विघ्नेश कृपां कुरु मयि प्रभो। यः पठेद् भक्तिभावेन हरिद्रागणनायकं तस्य विघ्नाः प्रणश्यन्ति सिद्धिर्भवति सर्वदा। धनं धान्यं सुखं शान्तिं पुत्रपौत्रसमन्वितम् आयुरारोग्यमैश्वर्यं ददाति हरिद्रगणपतिः। हरिद्राचूर्णसंयुक्तं पीतवस्त्रं मनोहरं भक्ताभीष्टप्रदं देवं वन्दे त्वां गणनायकम्। मन्दस्मितमुखाम्भोजं करुणारससागरम् सर्वलोकैकपूज्यं त्वां नमामि विघ्ननाशनम्। यस्य स्मरणमात्रेण चित्तशुद्धिर्विधीयते पापतापक्षयो भूयात् तं गणेशं नमाम्यहम्। पीतपद्मासने देव पीताभरणभूषित रिद्धिसिद्धिसमायुक्त कृपां कुरु गणाधिप। दीनबन्धो दयामूर्ते विघ्नराज नमोऽस्तु ते। अनाथनाथ सर्वेश रक्ष मां सङ्कटार्णवात्। भक्तियोगप्रदातारं ज्ञानविज्ञानकारणम् आनन्दमयविग्रहं वन्दे त्वां हेरम्बकम्। गृहक्षेमं धनं धान्यं सन्ततिं सौख्यमुत्तमम् त्वत्प्रसादान् महादेव लभेयं विघ्ननायक। अविद्यान्नाशयाशु त्वं विद्यां मे देहि शाश्वतीं। धैर्यं
यशः कीर्तिं प्रयच्छ गणपाधिप पीतचामरसेव्यं त्वां देवगन्धर्ववन्दितं सुरासुरनमस्कृत्यं भजे सिद्धिविनायकम् त्वदीयं चरणाम्भोजं भक्तहृत्कमले स्थितं स्मरामि सततं देव सर्वसौभाग्यहेतवे हरिद्राकल्पवृक्षोऽसि भक्तानां कामपूरकः यथाभिलषितं सर्वं देहि मे गणनायक सुविघ्नानि विनश्यन्तु सफलानि भवन्तु मे त्वत्कटाक्षप्रभावेण सर्वदा मङ्गलं भवेत् गङ्कारबीजसम्भूत गणेश जगदीश्वर हरिद्रावर्णदेवेश प्रसीद परमेश्वर हरिद्राभं सुवर्णाभं पीताम्बरधरं प्रभुं मोदकप्रियहस्तं तं वन्दे विघ्नविनाशकम् सिन्दूरारुणगात्रं त्वां पीतचन्दनचर्चितं भक्तानुग्रहकर्तारं वन्दे सिद्धिविनायकम् लम्बोदरं महाकायं चन्द्रकोटिसमप्रभं ज्ञानभक्तिप्रदातारं वन्दे त्वां गणनायकम् पीतपुष्पप्रियं देवं पीतगन्धानुलेपनं हरिद्रामोदसंयुक्तं भजे विघ्नविनाशनं यत्र त्वन्नाम कीर्तेत भक्तिभावसमन्वितं तत्र लक्ष्मी स्थिरा नित्यं सुखशान्तिर्विराजते दुःखदारिद्र्यनाशाय रोगशोकविनाशिने सर्वकार्यप्रसिद्ध्यर्थं नमस्ते हरिद्रगणपते विद्यां बुद्धिं बलं कीर्तिं सौभाग्यं च प्रयच्छ मे सङ्कटेषु सदा पाहि त्वमेव शरणं मम पीतवर्ण प्रभो देव करुणासागर प्रभो भक्तवत्सल विघ्नेश कृपां कुरु मयि प्रभो यः पठेद् भक्तिभावेन हरिद्रागणनायकं तस्य विघ्नाः प्रणश्यन्ति सिद्धिर्भवति सर्वदा धनं धान्यं सुखं शान्तिं पुत्रपौत्रसमन्वितम् आयुरारोग्यमैश्वर्यं ददाति हरिद्रगणपतिः हरिद्राचूर्णसंयुक्तं पीतवस्त्रं मनोहरं भक्ताभीष्टप्रदं देवं वन्दे त्वां गणनायकम् मन्दस्मितमुखाम्भोजं करुणारससागरम् सर्वलोकैकपूज्यं त्वां नमामि विघ्ननाशनम् यस्य स्मरणमात्रेण चित्तशुद्धिर्विधीयते पापतापक्षयो भूयात् तं गणेशं नमाम्यहम् पीतपद्मासने देव पीताभरणभूषित रिद्धिसिद्धिसमायुक्त कृपां कुरु गणाधिप
दीनबन्धो दयामूर्ते विघ्नराज नमोऽस्तु ते अनाथनाथ सर्वेश रक्ष मां सङ्कटार्णवात् भक्तियोगप्रदातारं ज्ञानविज्ञानकारणम् आनन्दमयविग्रहं वन्दे त्वां हेरम्बकम् गृहक्षेमं धनं धान्यं सन्ततिं सौख्यमुत्तमम् त्वत्प्रसादान् महादेव लभेयं विघ्ननायक अविद्यान्नाशयाशु त्वं विद्यां मे देहि शाश्वतीम् धैर्यं वीर्यं यशः कीर्तिं प्रयच्छ गणपाधिप पीतचामरसेव्यं त्वां देवगन्धर्ववन्दितं सुरासुरनमस्कृत्यं भजे सिद्धिविनायकम् त्वदीयं चरणाम्भोजं भक्तहृत्कमले स्थितं स्मरामि सततं देव सर्वसौभाग्यहेतवे हरिद्राकल्पवृक्षोऽसि भक्तानां कामपूरकः यथाभिलषितं सर्वं देहि मे गणनायक सुविघ्नानि विनश्यन्तु सफलानि भवन्तु मे त्वत्कटाक्षप्रभावेण सर्वदा मङ्गलं भवेत् गङ्कारबीजसम्भूत गणेश जगदीश्वर हरिद्रावर्णदेवेश प्रसीद परमेश्वर हरिद्राभं सुवर्णाभं पीताम्बरधरं प्रभुं मोदकप्रियहस्तं तं वन्दे विघ्नविनाशकम् सिन्दूरारुणगात्रं त्वां पीतचन्दनचर्चितं भक्तानुग्रहकर्तारं वन्दे सिद्धिविनायकम् लम्बोदरं महाकायं चन्द्रकोटिसमप्रभं ज्ञानभक्तिप्रदातारं वन्दे त्वां गणनायकम् पीतपुष्पप्रियं देवं पीतगन्धानुलेपनं हरिद्रामोदसंयुक्तं भजे विघ्नविनाशनम् यत्र त्वन्नाम कीर्तेत भक्तिभावसमन्वितं तत्र लक्ष्मी स्थिरा नित्यं सुखशान्तिर्विराजते दुःखदारिद्र्यनाशाय रोगशोकविनाशिने सर्वकार्यप्रसिद्ध्यर्थं नमस्ते हरिद्रगणपते विद्यां बुद्धिं बलं कीर्तिं सौभाग्यं च प्रयच्छ मे सङ्कटेषु सदा पाहि त्वमेव शरणं मम पीतवर्ण प्रभो देव करुणासागर प्रभो भक्तवत्सल विघ्नेश कृपां कुरु मयि प्रभो यः पठेद् भक्तिभावेन हरिद्रागणनायकम् तस्य विघ्नाः प्रणश्यन्ति सिद्धिर्भवति सर्वदा धनं धान्यं सुखं शान्तिं पुत्रपौत्रसमन्वितम् आयुरारोग्यमैश्वर्यं ददाति हरिद्रगणपतिः हरिद्राचूर्णसंयुक्तं पीतवस्त्रं मनोहरं
भक्ताभीष्टप्रदं देवं वन्दे त्वां गणनायकम् मन्दस्मितमुखाम्भोजं करुणारससागरम् सर्वलोकैकपूज्यं त्वां नमामि विघ्ननाशनम् यस्य स्मरणमात्रेण चित्तशुद्धिर्विधीयते पापतापक्षयो भूयात् तं गणेशं नमाम्यहम् पीतपद्मासने देव पीताभरणभूषित रिद्धिसिद्धिसमायुक्त कृपां कुरु गणाधिप दीनबन्धो दयामूर्ते विघ्नराज नमोऽस्तु ते अनाथनाथ सर्वेश रक्ष मां सङ्कटार्णवात् भक्तियोगप्रदातारं ज्ञानविज्ञानकारणम् आनन्दमयविग्रहं वन्दे त्वां हेरम्बकम् गृहक्षेमं धनं धान्यं सन्ततिं सौख्यमुत्तमम् त्वत्प्रसादान् महादेव लभेयं विघ्ननायक अविद्यान्नाशयाशु त्वं विद्यां मे देहि शाश्वतीम् धैर्यं वीर्यं यशः कीर्तिं प्रयच्छ गणपाधिप पीतचामरसेव्यं त्वां देवगन्धर्ववन्दितं सुरासुरनमस्कृत्यं भजे सिद्धिविनायकम् त्वदीयं चरणाम्भोजं भक्तहृत्कमले स्थितम् स्मरामि सततं देव सर्वसौभाग्यहेतवे हरिद्राकल्पवृक्षोऽसि भक्तानां कामपूरकः यथाभिलषितं सर्वं देहि मे गणनायक सुविघ्नानि विनश्यन्तु सफलानि भवन्तु मे त्वत्कटाक्षप्रभावेण सर्वदा मङ्गलं भवेत् गङ्कारबीजसम्भूत गणेश जगदीश्वर हरिद्रावर्णदेवेश प्रसीद परमेश्वर।